या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैस्तथा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ आगतानां सर्वेषां स्वागतं करोमि। सम्प्रति सम्प्रति महाकवेः कालिदासस्य रघुवंशस्य अभ्यासः वयम् अस्माभिः क्रियमाणमस्ति। प्रथमश्लोके सः उमामहेश्वरौ प्रणमति। यथा श्लोकं मया उक्तं वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। शब्दस्य तस्य अर्थस्य सम्यक् अवगमनाय पार्वती परमेश्वरौ कवि कालिदासः प्रणमति। अनन्तरं द्वाभ्यां श्लोकाभ्यां सः स्वस्य अल्पविषया बुद्धिः तथा च रघुवंशस्य महानता विषये महत् अन्तरं सूचयति। क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम्। स वदति मम अल्पविषया बुद्धिः अस्ति, परन्तु अस्य रघुवंशस्य महानता बृहत्तरा अस्ति। मम ध्वनि न श्रूयते वा? श्रूयते श्रूयते महोदय। सम्यक्तया श्रूयते। अस्तु, न केनापि लिखितं यत् ध्वनिः न आयाति इति। अस्तु, महदन्तरं सूचयति। स किं वदति? अयं वंशः सूर्यात् प्रभवति। तादृशस्य वंशस्य अहं वर्णनं कर्तुं मम सामर्थ्यम् अपि नास्ति, यतोहि मम बुद्धिः अल्पविषया अस्ति। मम परिस्थितिः कथं भवति? तथा अहं दुस्तरं सागरम् अस्ति, तस्मात् सागरात् अहं तरितुम् इच्छामि, परन्तु केन तरितुम् इच्छामि? एक लघु नौकया तरितुम् इच्छामि। अशक्यं दुस्तरं कार्यमिदं, परन्तु अहं कर्तुं गच्छामि इति सः सूचयति। तृतीयश्लोके सः किं वदति? सः वदति मन्दः कवियशः प्रार्थी गमिष्याम्युपहास्यताम् प्रांशुलभ्ये फले लोभाद् उद्बाहुरिव वामनः। सः वदति अहं मन्दः अस्मि, परन्तु मम लोभः अपि अस्ति। कस्य लोभः अस्ति? कवियशः प्राप्नोमि इति लोभः अस्ति। सर्वे मां महाकवि इति नाम्ना जानीयुः इति मनसि एका इच्छा अस्ति। तस्मात् हेतुः अयं कार्यं कर्तुं गच्छामि। अहं मन्दः अस्मि। मम परिस्थितिः कथं वर्तते? कवियशः प्राप्ति गमिष्याम् उपहास्यतां प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः। कश्चन वामनः एक वृक्षस्य अधोभागे तिष्ठति, परन्तु
फलं सः प्राप्तुम् इच्छति, फलम् उपरि शाखायां लम्बमानम् अस्ति, तं तत् प्राप्तुं सः इच्छति, बाहुः उद्बाहुः कृतम् अस्ति तेन, परन्तु सर्वे तं हसन्ति। तादृशमेव मम परिस्थितिः भवितुम् अर्हति इति सः चिन्तयति। मम परिस्थितिः, मम लघुबुद्धिशक्तिः अस्ति, मम तादृशम् अहं वामनः अस्मि इति सः वदति, परन्तु उन्नतायां शाखायां लम्बमानं फलम् अहं चिकीर्षामि, तादृशम् अहं प्रयत्नं करोमि इति अपि सः वदति। चतुर्थे श्लोके सः किं वदति? अस्तु, अहं मन्दः अस्मि, तितिर्षु अस्मि, मम अल्पविषया बुद्धिः अस्ति, तथापि पक्षान्तरे अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः। भवितुम् अर्हति, यत्र मम गतिः सञ्चारः अस्मिन् वंशे सञ्चारः सुलभः भवितुम् अर्हति। कथं? तत्र पूर्वसूरिभिः किञ्चित् वाग्द्वारं कृतं। वाग्द्वारम् इत्युक्ते किञ्चित् काव्यरचना, काव्यानि रचितानि सन्ति, अस्मिन् वंशस्य उपरि काव्यानि रचितानि सन्ति, तानि काव्यानि मया पठितानि अपि। अतः अहं चिन्तयामि मम अस्मिन् वंशे सञ्चारः सुलभतरः भवति। कथम्? एका बहु उत्तमा उपमा अपि दर्शयति। मणिः अस्ति, मणिमाला सर्वे जानन्ति खलु, मणिनां माला। एकैकं मणिषु एकं मणौ वयं रन्ध्रं कुर्मः। रन्ध्रम् इत्युक्ते छेदनं कुर्मः। यावत् पर्यन्तं तस्मिन् छेदः न भवति, तावत् पर्यन्तं सूत्रस्य गतिः अपि तस्मात् न भवति। तादृशमेव सः वदति, मणौ वज्रसमुत्कीर्णे सूत्रस्य इव मम गतिः भवति। यथा सूत्रस्य गतिः समुत्कीर्णौ मम समुत्कीर्णे मणौ भवति, तादृशमेव मम सञ्चारः अस्मिन् वंशे सुलभः भवति इति अहं चिन्तयामि। एतावत् पर्यन्तं कापि शङ्का नास्ति खलु एतस्मिन् विषये? अस्तु, पञ्चमश्लोकतः नवमश्लोकपर्यन्तम् एकं कुलकं वर्तते। कुलकम् इत्युक्ते ग्रुप्। एकनिमिषम् अहं शेर् करोमि। दृश्यते वा? आम्। अस्तु, एकः कुलकः भवति। कुलकं भवति, तस्मिन् कुलके किं भवति? तत्र एकमेव क्रियापदं भवति। अत्र एकेन क्रियापदेन चतुर्णां वा पञ्चानां वा षष्ठानाम् अन्वयः भवितुम् अर्हति। यथा वयं पूर्वस्मिन् वर्गे अस्माभिः दृष्टं। सः किं वदति? तो अहम् आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम्। अत्र सर्वे द्रष्टुं शक्नुवन्ति मन्ये। आमाम्। सो अहं, कर्ता इति अस्ति, सो अहं, परन्तु क्रियापदं नास्ति। अत्र केवलं विशेषणेनैव श्लोकस्य सम्पूर्णः भवति। सो अहम् आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम्। दीपक महोदय, भवन्तं को होस्ट करोमि कृपया। अहं सर्वेभ्यः निवेदयामि यत् सर्वे म्यूट् भवन्तु। यावत् कोऽपि प्रश्नः न भवति चेत् सर्वे म्यूट् भवन्तु। धन्यवादः। इदानीं पश्यतु, अत्र सर्वाणि विशेषणानि एव सन्ति।
चतुर्षु श्लोकेषु सर्वत्र विशेषणानि एव वर्तन्ते। यथा विधिहुताग्नीनां, यथा कामार्चितार्थिनां, यथा पराधदण्डानां, यथा कालप्रबोधिनां, त्यागाय संभृतार्थानां, सत्याय मितभाषिणां, यशसे विजिगीषूणां, प्रजायै गृहमेधिनां, शैशवेभ्यस्तविद्यानां, यौवने विषयैषिणां, वार्धके मुनिवृत्तीनां, योगे नान्ते तनुत्यजाम्। इदानीं नवमे श्लोके अस्ति विशेष तस्य क्रियापदं विद्यते। रघुणाम् अन्वयं वक्ष्ये, वक्ष्ये इति क्रियापदं वयं प्राप्नुमः। तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। सः वदति एतेषां रघूणाम् अहम् अन्वयं वक्ष्ये। कीदृशानां रघूणां? ये यानि यानि विशेषणानि तेन दृष्टा दत्तानि, तादृशानां लघूनाम् अन्वयम् अहं वक्ष्ये। वदिष्यति इति इदानीम् आरम्भं न करोति, वक्ष्ये इति सः वदति खलु। वयम् एकवारं श्लोकानाम् अध्ययनं कुर्मः। सोऽहमाजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम्, यथा विदेहुताग्नीनां, यथा कामार्चितार्थिनां, यथा पराधदण्डानां, यथा कालप्रबोधिनां, त्यागाय संभृतार्थानां, सत्याय मितभाषिणां, यशसे विजिगीषूणां, प्रजायै गृहमेधिनां, शैशवेभ्यस्तविद्यानां, यौवने विषयैषिणां, वार्धके मुनिवृत्तीनां, योगे नान्ते तनुत्यजाम्। रघूणामन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। बहु उत्तमान् श्लोकान् सः प्रयोगं करोति। अत्र पश्यन्तु, एकमेकं श्लोकं कृत्वा तस्य अर्थम् वयं ज्ञातुं प्रयतामहे। सोऽहम् आजन्मशुद्धानां, सोऽहं, that me, which that me, I have already talked about myself. Mandaha, Kaviyasha Prarthi, Tathapi Vamanah, Tadrisham Aham Vaktum Gacchami iti sah vadati. Ajanma Shuddhanam, Aphalodaya Karmanam, Asamudrakshitishana, Anaka Rathavartmanam. अत्र पदच्छेद मया लिखितमस्ति। कोऽपि पठन्तु। कः पठितुम् अर्हति? अहं पठामि वा? युगल महोदय, भवान् पठितुम् इच्छति वा? पठतु। आम्। पदच्छेदः। सः अहम् आजन्मशुद्धानाम् आफल उदय कर्मणाम् आसमुद्र क्षितिशानाम् आनाक रथ वर्तमानाम्। आफल, फल नास्ति खलु, आफल उदय कर्मणाम् आसमुद्र क्षितिशानाम् आनाक रथ वर्तमानाम्। परन्तु यथा वयम् अन्वयं कुर्मः तथा कीदृशं वयम् अध्याहारं कुर्मः। सो अहम् आफलोदय कर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् रघूणाम् अन्वयं वक्ष्ये इति वयम् ऐड् कुर्मः। अतो हि नवमे श्लोके इदं पदं विद्यमानम् अस्ति, परन्तु प्रति श्लोके यदा वयं कुर्मः तदेव तस्य अर्थः सम्भवति। अस्तु, इदानीं कथं पश्यतु। Now see the pattern of the shlokas. I'm just trying to say this. So those who have learned, who have some little bit idea about the samasah, te ज्ञातुं शक्नुवन्ति। आजन्मशुद्धानाम्, आङ् इति उपसर्गेण सह
यदा समासः क्रियते अव्ययी भाव समासः भवति। आजन्मनः, starting from my birth, starting from something, or ending up to something. Amaranam. So, ang upsarga, if added to samasta padam, it has two meaning. One starting from, and second one is ending up to. आ फलोदय कर्मणाम और आ जन्मनः, आरभ जन्मात् जन्मनः आरभ्य, starting from the birth. आ मरणम, मरण पर्यंतम. So there are two meaning of this avyayi bhav samasa. Now the second shloka yatha iti upasargah avyayam iti स्वीकृत्य पुनः अव्ययी भाव समासस्य वर्णनं क्रियमाणम् अस्ति. यथा इति अनतिक्रम्य इति वदति. यथा विधि विधिम् अनतिक्रम्य, not overlapping the vidhi, according to the procedure. Now, in the third shloka, all chaturthi vibhakti. Tyagaya sambhrutarthanam satyaya mitabhashinam yashase vijigishunam prajayai grahamedinam. सर्वत्र चतुर्थी विभक्ति. अनंतरम अष्टमे श्लोके सप्तमी विभक्ति. शैशवेभ्यस्त विद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम. अन्ते योगेन तनुत्यजाम. सर्वत्र सप्तमी विभक्ति. See the beautiful construction of this shloka. It's so beautiful. I mean it literally attracts that the power of Kalidas. I mean, it is not been given as Upama Kalidasiya. So the usage of the word is so powerful, so attractive. Astu. Nanim arthaha vayam vadamaha. Panchamasya shlokasya arthaha. Aham mandaha. Pantu ajanma shuddhanam. आजन्म जन्म आरभ्य वयं वाक्य विश्लेषणं कुर्मः. इदानीं किञ्चित् पदपरिचयं वयं कुर्मः. यदा वयं अन्वयं कुर्मः सर्वत्र पदानां परिचयं वयं प्राप्नुमः खलु. तद् परिचयं कथं वर्मते, आदौ क्रियापदं किं, विभक्ति विभक्तयः के का विभक्तयः सन्ति, तेषां निर्णयं वयं कुर्मः. कोऽपि प्रयत्नं कर्तुम् इच्छति वा? अहमेव करोमि. हाँ, अन्येभ्यः अपि अवसरं ददातु. अन्य कोऽपि? अहं प्रयत्नं करोमि. विजया महोदय वा? आम्, प्रयत्नं करोमि. हाँ, करोतु. अहं प्रयत्नं करोमि. विजया महोदय करोति. इदानीम् अनन्तरं षष्ठे श्लोके भवती करोतु. अहं मंदः मूढः अस्मि. कालिदास वाक्य विश्लेषण न करणीय. You just have to pick what is the kriya padam and the okay, vibhakti. like that. I thought of that. Okay. No. Vibhakti and the kriya padam. Okay, there is I don't think I can say any vibhakti is adhyahara. Asmi. No, vibhakti is not adhyahara. Sorry, kriyapadam is adhyahara asmi. Okay. अस्मि नास्ति. अस्मि इति नास्ति. ध्यानेन पश्यन्तु. मया किम् एतावत् पर्यन्तम् उक्तम्. अत्र अस्माभिः नवमे श्लोके विद्यमानं पदम् आजन्मशुद्धानाम् आफल उदयकर्मणाम् आसमुद्रदीक्षितिशानाम् आनाकरतवर्तनाम् रघूणाम् अन्वयं वक्ष्ये. So what will be the kriya padam? Vakshye. Vakshye. Oh, the last 9th shloka. Exactly. Okay. We are doing the anvaya of 5 shloka, 5, 6, 7, 8 and 9 together. Okay. So I have to tell about the vibhakti end of this one. Yes. Yes. Saha tad dakaranta No, pullinga. not vyakranamshaha. Just identify the visheshana. Prathama vibhaktau, dvitiya vibhaktau, shashti vibhaktau. Okay, like that. Saha aham prathama vibhakti.
आजन्म शुद्धानाम आपल शुद्ध सो एवरी अन्य सर्वे द्वितीय विभक्त्यान्तम् अस्ति न न ध्यानेन पश्यन्तु, ध्यानेन पश्यन्तु। आजन्म अन्य शुद्धानां हाँ, फॉर अन्य कोऽपि मा वदतु कृपया। आपल उदय कर्मणां फॉर कर्मन् शब्दस्य विभक्ति जानन्ति वा शुद्ध वा रामशब्दस्य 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 राम षष्ठी विभक्ति बहुवचनम् उत्तमम् उत्तमम्। इदानीं पश्यन्तु, मेल् अस्ति वा तत्र? sorry Do you see any similarity in between? yeah they are all षष्ठी विभक्ति बहुवचनम् उत्तमम्। So आजन्म शुद्धानाम् आफलोदय कर्मणाम् आसमुद्र क्षितीशानाम् आनाक रथवर्त्मनाम्. So these are all sixth vibhakti bahuvachanam except saha aham. These are all prathama vibhakti. Pashyantu. अन्वयार्थ इदानीं कथं वयं कुर्मः? वक्ष्ये अद्याहारं कर्ता अहं प्रथमा विभक्त्यान्त सो दृश्यते वा किञ्चित्? आं दृश्यते। अत्र चित्रं पश्यतु, या तस्मात् चित्रात् एव स्वीकरोतु। या सो अहं मूर्खम् अस्मि। मूर्खम् इति तत्र कुत्रापि न लिखितम्। मूर्खः अस्मि। अत्र मूर्खः इति पदस्य प्रयोगः अस्ति वा? मन्दः मन्दः नास्ति। सो अहम् आजन्म शुद्धानाम् आसमुद्र क्षितीशानाम् आनाक रथवर्तमान। अत्र मन्दः इति शब्दस्य कोऽपि प्रयोगः न क्रियते। पूर्वश्लोके आसीत् न? आम्, चतुर्थे श्लोके आसीत्। आम्। अत्र चित्रे पश्यन्तु, अत्र चित्रे किम् अस्ति? वक्ष्ये इति नवमात् श्लोकात् अस्माभिः स्वीकृतं खलु? वक्ष्ये प्रश्नं पृच्छतु, कः वक्ष्ये? अहम्। अहं वक्ष्ये। अहम् अत्र कर्मः अस्ति वा? नास्ति। तर्हि अत्र अन्वयम् इति कर्मः नवमे श्लोके विद्यमानम् आसीत् खलु? अहम् अन्वयं वक्ष्ये कर्मपदम्। इदानीं कीदृशानां रघूणां कस्य अथवा केषाम् अन्वयं वक्ष्ये? रघूणाम् अन्वयं वक्ष्ये। कीदृशानां रघूणाम्? इदानीं चत्वारि विशेषणानि So you are सन्ति। bringing the 9th shloka and then because without using that shloka we cannot do it. Okay. So वक्ष्ये, कः वक्ष्ये? अहं वक्ष्ये। अहं किं वक्ष्ये? अहम् अन्वयं वक्ष्ये। अहं केषाम् अन्वयं वक्ष्ये? अहं रघूणाम् अन्वयं वक्ष्ये। कीदृशानां रघूणाम् अन्वयम् अहं वक्ष्ये? आजन्मशुद्धानाम् आफलोदय कर्मणाम् आसमुद्र क्षितीशानाम् आनाक रथवर्त्मनाम् रघूणाम् अन्वयं वक्ष्ये। अवगच्छन्ति वा? इदानीम् अवगतवती। उत्तमम्। अन्य अत्र कोऽपि संशयः नास्ति खलु? महोदय, अनुवयम् अस्ति अत्र, तो अनुवयम् अर्थं किं विवरणम्?
अत्र अन्वयस्य अर्थः अस्ति तस्य विषये विषयेण वर्णं परिवार सम्बन्धे ये परिवार सम्बन्धी ये राजानः सन्ति तेषां विषये अहं वर्णनं करोमि इति अर्थः। अस्तु राम विषये राम केवलं एवं राम परिवार नास्ति, विषये केवलं राम नास्ति खलु, अत्र दिलीपः राम अस्ति, एवं रघु रिलेटिव अस्ति, एंड परिवार अजः अस्ति। रघुकुलस्य चर्चां रघुकुलस्य विषये रघुकुल विषये आम्, रघूणाम् अन्वयं वक्ष्ये इति अर्थः। महोदय वक्ष्ये इति वच् धातु आत्मनेपदी भवति वा? ब्रूयिङ् आम्। धातु, ब्रूयिङ् धातु, धातु महोदय क्षिति पदस्य मीन् क्षिति तरितुम् अहम् आगच्छामि। क्षिति इत्युक्ते भूमिः। इदानीं वयं तान् अर्थान् अवबोधयितुं प्रयत्नं कुर्मः। किं तेषां किं वर्णयितुम् इच्छति सः अहम् अत्र मया पूर्वमुक्तं मर्यादा मरणपर्यन्तम् अभिविधिः स्टार्टिंग फ्रॉम आजन्म जन्मन आरभ्य। सो आङ् इति उपसर्गस्य यदा प्रयोगः भवति इति आङ् मर्यादा अभिविध्यर्थे इति सूत्रेण अव्ययीभाव समासः भवति। सो आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाक रथवर्त्मनाम्। Last time we had discussed about the artha of each and everything. So आजन्म शुद्धानाम्, जन्मना ते शुद्धाः आसन् इति अर्थः। सर्वेषु संस्कारेषु षोडश संस्कारेषु ते शुद्धाः आसन् इति अर्थः। आफलोदय कर्मणाम् इत्युक्ते यथा वयं कोऽपि कार्यं हस्ते स्वीकुर्मः तर्हि यावत् पर्यन्तं तस्य फलस्य उदयः अथवा फलस्य उदयः न भवति, वयं परिणामं न प्राप्नुमः, तावत् पर्यन्तम् अस्माभिः तं कार्यं न त्यक्तव्यम्। तादृशमेव ते सर्वे राजानः ये कार्याणि तानि स्वीकृतानि ते यावत् पर्यन्तं तेषाम् उदयः अथवा फलं न प्राप्यते तावत् पर्यन्तं ते कर्तुं गच्छन्ति, ते प्रयतन्ते यावत् पर्यन्तं तस्य फलस्य उदयः न भवति। So unless and until they are getting the result out of it, they were not stopping that work. Okay? आसमुद्रक्षितीशानाम्, आसमुद्र समुद्र पर्यन्तम्, आसमुद्रक्षितीशानां, क्षितिः इत्युक्ते भूमिः, न केवलं भारतं वा पाकिस्तान वा श्रीलंका पर्यन्तं, समुद्र सर्वत्र पृथिव्यौ तेषां राज्यम् आसीत्। ते चक्रवर्तिनः सन्ति। बहुभिः राजानः अपि भवन्ति, परन्तु ते सर्वे राजानः रघूणां कार्यमेव कुर्वन्ति। एकातपत्रम् इति वयं द्वितीय सर्ग वयं प्राप्नुमः। एकातपत्रम् अस्ति। एकाचपत्रं मतलब अंडर कवरिंग अंडर वन सिंगल अम्ब्रेला। इदानीम् आनाक रथवर्त्मनाम्। Excuse me, there is lot of noise from somebody, Rajyasree Ganeshan. Can we ask her to mute, please? धन्यवादः। सर्वे म्यूट भवन्तु। यदा प्रश्नः भवति चेत् पृच्छन्तु अनम्यूट कृत्वा। सर्वेभ्यः किञ्चित् क्लिष्टः भवति। अस्तु, इदानीम् अत्र पश्यन्तु। आनाक रथवर्त्मनाम्। अत्र न वर्तते अकं यत्र इति नाकः। नाकः अत्र स्वर्गः। अकम् इत्युक्ते दुःखः। न वर्तते दुःखं यस्मिन् सः तत् किञ्चित् तत् प्रदेशः, सः प्रदेशः इति नाकः इति वर्तते। आनाक रथवर्त्मनां। वर्त्मन् इत्युक्ते मार्गः। सो
तेषां रथानां गतिः स्वर्गपर्यन्तम् अपि आसीत्। ते रथं स्वीकृत्य स्वर्गपर्यन्तं गन्तुं शक्नुवन्ति स्म। So they could fly, they could take in all the direction. दशसु दिक्षु तेषां रथानां गतिः भवति। अस्तु। सो सर्वे अवगन्तुं शक्नुवन्ति वा? आजन्मशुद्धानाम्, आफलोदयकर्मणाम्, आसमुद्रक्षितीशानाम्, आनाकरथवर्त्मनां रघूणाम् अन्वयं वक्ष्ये। आम् आम् कोऽपि सन्देहः नास्ति? हरि ओम वदतु महोदय। वदतु, नमो नमः शृणोमि। महोदय। नमो। अत्र आ अर्थमस्ति पर्यन्तम्, हाँ आ ब्रह्म भुवनालोका पर्यन्तम्। हाँ हाँ, और नॉट अत्र पर्यन्तम्। प्रथम सो नो नो नो, प्लीज हाँ अंडरस्टैंड। पर्यन्तं नास्ति अत्र। आजन्मशुद्धानां जन्मनः आरभ्य। So not every time it's permanent. Ang upasarga is used to denote both. Right? So starting from and ending to. So atra आजन्म महोदय शुद्धानां जन्मन वदतु वदतु, हम शृणोमि। महोदय आ अर्थम में एक तो अप टू दैट और एक मत इंक्लूसिव ऑफ दैट वन। यस यस, स्टार्टिंग फ्रॉम दैट एंड अप टू दैट। हाँ, एंड अप टू दैट और अप टू दैट, on touching up to that one. हाँ, when I say आसमुद्र क्षितीशानां, so समुद्र पर्यन्तं तेषां राज्यम् आसीत् इति अर्थः। inclusive of समुद्र अपि। समुद्र कुत्र? क्षितीशानां। समुद्र तो क्षिति न भवति खलु, भूमिः समुद्रे तो न भवति। That is why there is आसमुद्र क्षितीशानां, up to the land, up to the sea. touching point of the समुद्र। Exactly. Up to the touching point of the समुद्र। हाँ, all the lands up to the समुद्र और क्षितिशा तावत् पर्यन्तं तेषां राज्यम् आसीत् इति अर्थः। अन्य कोऽपि प्रश्नः? हरि ओम् महोदय, नमस्ते। वदतु वदतु। क्षितीशः इत्युक्ते भूमिः वा? क्षिति इत्युक्ते भूमिः, क्षितीशाः क्षितेः ईशाः क्षितीशाः, क्षितेः ईशाः, लॉर्ड ऑफ द भूमि, क्षितेः ईशाः क्षितीशाः। अस्तु अस्तु अस्तु, धन्यवादः। भवान् अनाक इत्युक्ते किम्? अनाक आनाक, नाक इत्युक्ते स्वर्गः। स्वर्गपर्यन्तं रथानां मार्गः आसन्। आनाक रथवर्त्मनां, वर्त्मना इत्युक्ते मार्गः। तो आनाक स्वर्गपर्यन्तं ते स्वकीयं रथं स्वीकृत्य गन्तुं शक्नुवन्ति। So they had roads up to the Swarga. That is the meaning. नाक इत्युक्ते स्वर्गस्ति वा? नाक इत्युक्ते स्वर्गः। न वर्तते अकं यस्मिन् सः नाकः। अकम् इत्युक्ते दुःख तत्र न भवति। न अकं नञ् बहुव्रीहि समास। अत्र पश्यन्तु महोदय, मर्यादार्थे अभिविधिः टेक्निकल पदम् अस्ति वा? मर्यादा इत्युक्ते it denotes up to. So amaranam, if I say amaranam, marana paryantam, not including maranam, marana paryantam. And abhividhi, starting from ajanmanaha. If I say starting from janmanaha arabhya. अस्तु, इदानीं पश्यन्तु। सः अहम् आजन्म शुद्धाः, आजन्मन इति जन्म आरभ्य, आजन्म शुद्धानाम्, आजन्मः शुद्धाः तेषाम्, आजन्म शुद्धानाम्। शुद्ध धातु दिवादि कृत प्रत्यय कृदन्त अस्ति। नौ फल उदय, फलस्य उदयः, फलोदयः, षष्ठी तत्पुरुषः।
आफलोदयम् अव्ययीभाव समास फलोदयम् अभिवाप्य यावत् पर्यन्तं फलस्य प्राप्ति न भवति तावत् पर्यन्तम् आफलोदय कर्मणाम् आफलोदयं कर्मं येषां ते आफलोदय कर्मणाम् महोदय आफलोदय कर्मणाम् अकारान्त शब्दं वा नकारान्त शब्दं येषां ते कर्मणा किं लिखितमस्ति अत्र अस्तु अस्तु धन्यवादः फलस्य उदयः आफलोदयं फलोदयं फलस्य उदयः फलं फलोदयम् अभिवाप्य तावत् पर्यन्तम् आफलोदय कर्मणाम् आफलोदयं कर्मं येषां ते आफलोदय कर्माणां कर्माणः तेषाम् afala udaya. Now what is the construction of this afala udaya? Udaya it's ut upsargena saha inagata dhatu anantaram ghai pratyaya. Afala udaya anantaram karman iti napunsaklinga shabda. इदानीं आसमुद्रम समुद्रम अभिवाप्य आसमुद्र क्षितिः आसमुद्रम क्षितिः समुद्र पर्यन्तं क्षितिः भूमिः आसमुद्रम क्षितिः आसमुद्र क्षितिशाः आसमुद्र क्षितेः ईशाः ईशाः लॉर्ड्स துணியெல்லாம் எடுக்கிறதுக்காக வந்தேன். இல்ல மிஷின் இன்னும் போடணும்னா கூட ஆமா போடணும். म्यूट भवन्तु कृपया सत्या भगिनी म्यूट भवन्तु भगिनी क्षम्यताम् आसमुद्र क्षितिशाः आसमुद्र क्षितेः ईशाः ईशाः इत्युक्ते स्वामिनः लॉर्ड आसमुद्रं क्षितिशाः तेषाम् आसमुद्र क्षितिशानां क्षितिः इत्युक्ते भूमिः इकारान्त स्त्रीलिंग शब्द आफल कर्तुं किम् आफल आफलोदय अस्ति आगच्छति आफलोदय कर्मणां फलम् अभिवाप्य यावत् पर्यन्तं फलस्य उदयः न भवति तावत् पर्यन्तं ते कार्यं कुर्वन्ति स्म गीता में जो श्लोक महोदय आफल तो उसमें तो कि फल प्राप्ति के बिना गीता का मैं अभी नहीं बता सकता मैं यहाँ पर आप कंसंट्रेट करें तो ठीक रहेगा अस्तु अस्तु धन्यवाद जब हम गीता पढ़ेंगे तब हम गीता के हिसाब से भी बताएंगे ठीक है आनाक रथ वर्त्मनाम रथवर्त्म रथस्य वर्त्म वर्त्म इत्युक्ते मार्गः षष्ठी तत्पुरुष नाकः न विद्यते अकम् अकम् इत्युक्ते दुःखं यस्मिन् सः नाकः आनाकं नाकम् अभिव्याप्य नाकं पर्यन्तम् आनाक रथवर्त्मनाम् आनाकं रथवर्त्म येषां ते आनाक रथवर्त्मानः नौ तेषाम् नाक नय विद्यते नय समास नय समास नय बहुव्रीहि समास वर्त्मन इत्युक्ते मार्गः नकारान्त नपुंसकलिंग शब्द नाकः स्वर्गः अकारान्त पुल्लिंग शब्दः वक्ष्ये ब्रूयि धातु अदादिगणस्य धातु अस्ति कर्तरि आत्मनेपदी लृट् लकार उत्तम पुरुषः एकवचन वक्ष्ये इति भविष्यत्काले भवति वदिष्यामि इति अस्मिन् श्लोके कोऽपि सन्देहः अस्ति वा न महोदय अग्रे गन्तुं शक्नुमः महोदय महोदय तत्रैव आसमुद्रं समुद्रम् अभिव्याप्य तत्र अभिविधिः अस्ति खलु आसमुद्रम् आसमुद्र अभिव्याप्य समुद्र पर्यन्तमेव समुद्र आरभ्य न समुद्र आरभ्य मर्यादार्थे हाँ
भावार्थः कोऽपि पठतु। दक्षा भगिनी पठितुम् अहं वदामि वा? दक्षा भगिनी पठितुम् इच्छति। म्यूट् करोतु। अस्तु, अन्य को अहं वदामि सुजाता। दक्षा भगिनी प्रयत्नं करोति। न शक्यते किम्? अस्तु, अन्य कोऽपि पठतु। अहं पठामि वा? सुजाता सुजाता भगिनी पठतु। अहं वदामि। अहं कविः जन्मना आरभ्य शुद्धचरित्राणां फलप्राप्तिं पर्यन्तं स्वीकृतात् कार्यात् येन विरताः अभवन् तादृशानां ये पर्यन्तां समग्रां भूमिं शासितवन्तः तादृशानां ये देवासुर युद्धेषु इन्द्रस्य सहायार्थं देवलोकं प्रति स्वरथेन एव अगच्छन् ततः आगच्छन् च तादृशानां रघूणां अन्वयं वक्ष्ये। वक्ष्ये इति भवति, टङ्कणदोषः अस्ति। वक्ष्ये। English meaning, I shall describe the race of Raghus who were pure, active, ruled over the world and had connection with heaven. अस्तु, पूर्वस्मिन् वर्गे केनापि पृष्टं यत् आङ्ग्लभाषायाम् एव अर्थः लेखनीयं मया इति इंग्लिश मीनिंग अपि मया स्थापितं। सम्यक्। अग्रे सरामः। आमाम्। कोऽपि श्लोकं पठतु। एकवारम् अहं पठामि, अनुवदतु। यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनां। पठतु। पठामि वा? एकैकं कृत्वा अहं पठामि महोदय। द्वित्रजनाः पठतु। दीपक महोदय आरम्भं करोतु एकवारम्, अनन्तरं रीटा भगिनी वदति, अनन्तरम् अन्नपूर्णा भगिनी वदति। त्रयजनाः पर्यन्तं। विधिहुताग्नीनां यथा कामार्चितार्थिनां यथापराधदण्डानां यथा कालप्रबोधिनाम्। उत्तमं। रीटा भगिनी। यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनां। बहु उत्तमम्। अन्नपूर्णा भगिनी। यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनाम्। उत्तमम्। लेखक महोदय, भवान् पदच्छेदं कर्तुं शक्नोति वा? आम् महोदय, प्रयत्नं करोमि। धन्यवादः। यथा विधिः हुताग्नीनां यथा कामार्चितार्थिनां यथा कामार्चितार्थिनां समस्तपदम् अस्ति एव। समस्तपदम् आम्। यथा कामार्चितार्थिनां यथापराधदण्डानां यथा कालप्रबोधिनाम्। उत्तमं। सर्वे चत्वारः। इदानीं तस्य वर्णनं करोति वा, यथा अस्माभिः पूर्वं कृतम्? आम्। यथा विधिः, विधिम् अनतिक्रम्य। अनन्तरम् आदौ वयं किं कुर्मः? आदौ वयं क्रियापदं स्वीकुर्मः, अनन्तरं विभक्तयः पश्यामः। अन्वयार्थम् अस्माकं सहायता भवति। वक्ष्ये। अन्य कोऽपि मा वदतु। आम्, वक्ष्ये नवमश्लोके अस्ति। वक्ष्ये
कः कथं वक्ष्ये कः वक्ष्ये अहं वक्ष्ये हाँ, कालिदासः। इदानीं वदतु। अहं यथाविधि हुताग्नीनाम् इत्युक्ते हवनस्य अग्नीनां यथा कामार्चितार्थिनां यथा ये काम इत्युक्ते इच्छवः इच्छाः सन्ति ते तथा एव अत्र अनतिक्रम्य नास्ति यथा न काम so यथा here yathavidhi is अपराधदण्डानाम् according to अकॉर्डिंग टू धन्यवादः यथा अपराधदण्डानां यथा अपराधिनां दण्डं दीयते अथवा यथा कालप्रबोधिनां यथा कालस्य उचितकाले इत्युक्ते कालम् अनतिक्रम्य अत्र प्रबोधिनां अवगत तेषां प्रबोधः तेषां अभवत्। प्रबोधनं भवति। उत्तमम् उत्तमम्। धन्यवादः। इदानीं वयं पश्यामः ये वेदानुसारेण नित्यम् अग्निषु होमम् अकुर्वन् यथाविधि हुताग्नीनां तैः अग्नैः हुतः परन्तु सामान्य रूपेण न whatever comes to my mind I will do it according to that is no यथाविधि यथा वेदेन उक्तम् अस्ति तद्वदेव अहं करोमि यथाविधि हुताग्नीनाम्। अस्तु यथा इत्युक्ते एक प्रोसीजर् भवति वा किमपि यदा भवन्तः किमपि कर्तुं गच्छन्ति चेत् एक प्रोसीजर् भवति विधिः भवति यदा वयं विधिम् अनुसरामः तथा कार्यस्य उदयः अपि कार्यस्य फलम् अपि सुलभतया लभ्यते। यथा कापि कक्षा अस्ति तस्यां बहु छात्राः पठन्ति ते सर्वे छात्राः प्रथमं स्थानं प्राप्तुम् इच्छन्ति परन्तु सर्वे छात्राः तु न प्रथमं स्थानं प्राप्नुवन्ति खलु तेषु एकमेव छात्रः प्राप्नोति। कथं प्राप्नोति तेन किं क्रियमाणमासीत् यथाविधि पठनं क्रियमाणमासीत्। छात्राः वदन्ति मया पठनं कृतं मया अध्ययनं कृतं तथापि अहं प्रथमं स्थानं न प्राप्तं किमर्थं न भवान् अथवा भवन्तः यथाविधि पठनं न कुर्वन्तः अतएव प्रथमं स्थानं न लब्धम्। So whatever you have to do following the procedure. Whatever procedure is laid down by our Rishi Muni, according to that they were following, and we also have to follow the same procedure to get our work done quickly and as per the result we want. Okay. ये दुष्टानां ये इष्टवस्तुदानेन याचकान् सत्कृतवन्तः। सो यथा कामार्चितार्थिनां यथा कामम् अतिथयः आगच्छन्ति खलु मह्यं ददातु मम इच्छा अस्ति मह्यं क्षेत्रं ददातु मह्यं धनं ददातु ते सर्वे राजानः तेभ्यः सर्वेभ्यः अतिथिभ्यः यथा कामं यथाशक्तिं दानं ददति स्म। सो यथा कामार्चितार्थीनां ये कामम् अर्चयति प्रार्थयते तादृशानां मनसि यत् कामम् आसीत् इच्छा आसीत् तादृशां ते दानं कुर्वन्ति स्म। यथा कामार्चितार्थीनां यथा अपराधदण्डानां यथा अपराध अस्ति तद्वदेव दण्डः अपि भवति। इदानीं सामान्यतः वयं पश्यामः खलु ये सर्वकारिणः अधिकारिणः सन्ति
ते किं कुर्वन्ति यदा तस्य कोऽपि फैमिली मध्ये अस्ति वा तेषां किञ्चित् मित्रमासीत् अस्ति, तेभ्यः न्यूनं दण्डं ददाति। यत् किमपि दोषः तैः कृतः परन्तु न्यूनं दण्डमेव ददाति। परन्तु यथा कोऽपि सामान्यजनः तेन समान एव कार्यं कृतं, दोषः कृतः, ते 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 राजानः, सर्वकारिणः अथवा अधिकारिणः महत्तरं दण्डं दण्डयति। परन्तु ये रघुणा ये रघवः सन्ति ते तादृशाः नासन्। यथा अपराध तादृशम् एव दण्डः अपि ते ददति। सो यथा अपराध दण्डानां यथा काल प्रबोधिनां। प्रबोध इत्यस्य अर्थद्वयम्। प्रबोध इत्युक्ते प्रभातकाले य उत्थाय प्रातःकाले उत्थाय स्वकीयं कार्यं समाप्य राज्यकार्यम् आरम्भं कुर्वन्ति स्म। बहूनि कार्याणि तेषां सन्ति खलु। ते स्वकीयप्रभाते उत्थाय ब्रह्ममुहूर्ते उत्थाय सर्वाणि कार्याणि आरम्भं कुर्वन्ति। अनन्तरं प्रबोध इत्यस्य अन्य अर्थः अपि भवति। यथा काल तेषां प्रबोधः भवति, प्रबोध इत्युक्ते मोक्षः अपि भवति। मोक्षः कथं भवेत् ते सर्वे जानन्ति। ते तादृशं कार्यमेव करोति यत् यथा कालं ते मोक्षः अपि प्राप्नुवन्ति। यथा काल प्रबोधिनां तेषां रघूणाम् अन्वयम् अहं वक्ष्ये। सो यथा उत्थानादि आरभ्य सर्वकार्ये सर्वदा च जागरूकाः आसन्, तादृशानां रघूणाम् अन्वयम् अहं वक्ष्ये इति अर्थः। उत्थानादेः अर्थं किम्? उत्थानादेः मतलब when you get up you have some different things to do, right? You comb, you brush your teeth, you take your tea and you go to the loo and everything. So स्वस्य कार्याणि समाप्य उत्थान आदिः कार्याणि समाप्य ते राज्यकार्यस्य आरम्भं करोति। उत्थानादे after getting up, getting up and finishing all their personal karyam. So they were after doing the puja and snanam ityadayah karyani samapya te rajya karyam kurvanti. Ready to act anytime, Maurya? Yeah, I mean ready to act once in they get up early because they have so many works to do, and as we have done in the previous shloka, so यथा यावत् पर्यन्तं कार्यस्य समाप्ति न भवति तावत् पर्यन्तं ते कार्यं हस्ते कुर्वन्ति एव। यथा आफलोदय कर्मणां। So what they have done, what their karyam they have in their hand, यावत् पर्यन्तं तस्य समाप्तिः न भवति, तस्य फलस्य प्राप्तिः न भवति, तावत् पर्यन्तं ते कार्यरताः भवन्ति स्म। So when they get up early, they have enough time in their hand so to finish all the work. And in the different meaning, so prabodha ityukte moksha. So after at a certain age, they used to get the moksha also. Atra pashyantu anvayam vakshye, it will be common. Raghunam anvayam vakshye so aham, that will be common everywhere. Now we are using Shashtyanta Padam, will be similar to what we had done. So aham, anvayam, raghunam, then visheshanani. सप्तमी विभक्ति नास्ति, सप्तमं स्थानम् अस्ति। पश्यन्तु, so aham stands in the first. Aham यथा विधिहुताग्नीनां second, यथा कामार्चितार्थिनां third, यथा अपराधदण्डानां fourth, यथा कालप्रबोधिनां fifth, and then raghunam anvayam vakshye. Vakshye is the eighth position. So last.
सम्यक्। So this is the position of the particular padam. दीपक महोदय, भवान् एकवारम् अन्वयं करोतु। अन्म्यूट् भवन्तु कृपया। अन्म्यूट् भवन्तु। वक्ष्ये क्रियापद लुट् लकार प्रथम पुरुष सॉरी उत्तम पुरुष एकवचन अहम कर्ता न न न एखने अन्वयः करणीयः भो महोदय। प्रश्नान् पृच्छन्तु। अस्तु अस्तु अहम रघुणाम एक मिनिट आकांक्षाक्रमेण अन्वयं करोतु। कः वक्षे एव। वक्ष्ये कः वक्ष्ये अहम वक्ष्ये केषां वक्ष्ये किं वक्ष्ये किं किं वक्ष्ये अन्वयम् अन्वयं वक्ष्ये कस्याम् अन्वयं वक्ष्ये रघुणाम् अन्वयं वक्ष्ये केषाम् अन्वयं वक्ष्ये कीदृशानां रघुणां यथा विधि उत्तमग्नीनां यथा कामार्चितार्थिनां यथा अपराधदण्डानां यथा काल प्रभृतीनाम् अहं वक्ष्ये। इदानीम् अन्वयः क्रमाङ्कः पदस्य क्रमाङ्कः मया दत्तमस्ति। अहं यथा विधि हुताग्नीनां यथा कामार्चितार्थिनां यथा अपराध दंडानां यथा काल प्रबोधिनां रघुणाम् अन्वयं वक्ष्ये। उत्तमम्। सर्वे अवगन्तुं शक्नुवन्ति? आम् महोदय। यथा विधि हुताग्नीनां ये विधिपूर्वकम् अग्नीन् उपासितवन्तः यथा कामार्चितार्थिनां ये याचकां यथेष्टं दानेन सत्कृतवन्तः यथा अपराधदण्डानां ये अपराधानुसारेण दुष्टान् दण्डितवन्तः यथा कालप्रबोधिनां ये सर्वेषु सन्दर्भेषु जागरूकाः भवन्ति। प्रबुद्ध इत्युक्ते प्रबोधनशीलः अपि अलर्ट कॉन्शियस इन दैट सेंस अपि। ये देवता यज्ञे अतिथि संस्कारे दण्डधर्ते प्रजापालने समयपालने च जागरूकः इत्यर्थः। महोदय संधि तो इसमें एक ही स्थाने अभवत् यथा अपराधदण्डानां। हाँ पूर्व रूप संधि अस्ति तत्र। नहीं, कैसे पूर्व रूप हुई बताइए मुझे। पूर्व रूप संधि अस्ति अत्र। नहीं, पूर्व रूप कैसे होती है बताइए, शांति से विचारिए आप। और कोई नहीं बोलेगा प्लीज। अव्यय भाव अस्ति ना? नहीं नहीं, और कोई नहीं बोलेगा, और कोई नहीं बोलेगा। अत्र यथा और अपराध है, उसमें कौन सी संधि होनी चाहिए? तत्र हाँ अकारस्य लोपः अभवत्। हाँ तो सब जहां पर अकार का लोप होता है वहां पर पूर्व रूप होती है क्या? नहीं होती है। तो आप सवर्ण दीर्घ संधि करेंगे तो उसमें भी तो अकार का लोप होगा। हाँ नहीं हाँ सवर्ण दीर्घ संधि करेंगे तो क्या होगा इसमें? ओ सवर्ण दीर्घ संधि तो मतलब कि एक आदेश भवति। नहीं, हाँ तो इसमें यही तो है। ये तो खाली एक खंड लिखा गया है कि इसमें अकार था। सवर्ण ये एक लिखने की प्रक्रिया है। ये एक लिखने की प्रक्रिया है, मैं उसके ऊपर में बोलने वाला था। सवर्ण दीर्घ संधि अस्ति। सवर्ण दीर्घ संधि तथा एक स्टाइल ऑफ लिविंग writing Sanskritam, even if it is Savarna Dirgha Sandhi, because we don't know whether the next word would be Akaranta or Akaranta, or Ikaranta or Ikaranta. So Akaranta or Akaranta होने से, if it is an ह्रस्व akara,
will have a one khandakara avagraha. If it is akara, it will have a double avagraha. So you will डबल find वगैरह भी माइट में अधि अधि है कोई भी राजा आगच्छति, यहाँ पर आप देखिए डबल अकार है, तो हाँ आपको राजा गच्छति भी हो सकता है, लेकिन राजा गच्छति हम बोलेंगे तो राजा, हम लोग के माइंड में डाउट होगा वो राजा आ रहा है ना जा रहा ठीक है ना, तो इसीलिए उसको दिखाने के लिए उसके ऊपर में खंडक किया जा डबल रहा है। डबल अवग्रह हाँ, डबल अवग्रह करने से हम लोग को मालूम हो जाएगा कि राजा आगच्छति। आगच्छति आगच्छति सम्यक बहु सम्यक इदानीं अत्र यथा पूर्वमुक्तं यथाविधि हुताग्नीनां सर्वत्र अव्ययीभावसमासः। हुताग्नि अत्र पश्यतु यथाविधि हुता प्रश्नः अस्ति वा? प्रश्नः अस्ति वा? अस्तु, यथाविधि हुताग्नीनां, यथाविधि हुताग्निन् इति प्रातिपदिकं, नकारान्त पुल्लिंग षष्ठी बहुवचनम्। यथाविधि विधिम् अनतिक्रम्य, according to the procedure। यथाविधि हुताः, यथाविधि हुता, यथाविधि हुताग्नीनां, यथाविधि हुताः अग्नयः यैः ते, यथाविधि हुताग्नयः तेषां। So these are all bahurihi samasa. We are taking in the samasa, we take two padas as a to make the samasta padam. So gradually I have shown that these are how it has been done. महोदय यथाविधि हुता, नकारान्तं कुत्र अस्ति अग्निन शब्द होगा ना, यथाविधि हुताग्निन शब्द होगा, अग्निन अग्निन शब्द होगा तो अग्नि इति हाँ उसमें आएगा, तो अग्नि ना आएगा। और क्या कामार्चितार्थिन शब्द होगा, अस्तु गुणिन शब्दवत्। अस्तु नकारत हाँ, लास्ट में न भवति तत्र यथाविधि विधिम अनतिक्रम्य, according to the procedure। यथाविधि हुताः, so यथाविधि हुताः, they made the yagas according to the procedure। now हताविधि हुताग्नयः, यथाविधि हुताः अग्नयः यैः ते, यथाविधि हुताग्नयः, and तेषां यथाविधि हुताग्नीनां। अतः हृत शब्द है जो है यहाँ पर, यही धातु है भवादि तब प्रत्यय कृदंत शब्द है हुतः, और अग्नि इकारांत पुल्लिंग शब्द अग्नि। यथा कामार्चितार्थिनां, महोदय भवान् तो अवदत् कि अग्निमत कि इकारान्त नास्ति नकारात् अस्ति। अग्नि ने कहा बोला, ये पूरा का पूरा मैंने बोला, अग्नि शब्द पुल्लिंग है। अग्नि नकारांत, हाँ अग्नि है वो इकारांत है, लेकिन यहाँ पर हम तो जो अग्नि को कर रहे थे वो इसके संदर्भ में यूज हो रहा है ना। हाँ जैसे गुण शब्द है वो अकारांत है, गुणिन शब्द से आता है, ठीक। यथा कामार्चितार्थिनां, यथा कामम, कामम अनतिक्रम्य, सो अकॉर्डिंग टू देयर विशेष। यथा कामार्चिता, यथा कामम अर्चिताः, तो अर्चिताः ये जनाः किमपि प्रार्थनां कुर्वन्ति, तेभ्यः ते राजानः ददति स्म इति अर्थः। यथा कामार्चितार्थिनां, यथा कामार्चिताः अर्थिनः यैः ते, सो रघवः कीदृशाः आसन्, ते सर्वेभ्यः यथा कामार्चिताः अर्चयः ते सन्ति, तान् तेभ्यः ददति। यथा अपराधदण्डानां, दण्डिन शब्द,
अत्र नकारान्त नकारान्तमेव लिखितमस्ति। अस्तु महोदय फर्स्ट वन यथा कामार्चितार्थिन शब्द हाँ और कामार्चितार्थी शब्द which one महोदय? कामार्चितार्थी विल बी प्रथमा विभक्ति एक वचन, लाइक गुणिन शब्द गुणी गुणिनौ गुणिनः। गुणिन नकारांत शब्द दंडा दंडान। I am little bit confused about this. It's akaranta or nakaranta किं भवेत् तत्र किञ्चित् मया अपि चिन्तव्यम्। महोदय तत्र दण्डिन् नास्ति, दण्डः अस्ति, तत् कारणात् अकारान्तः अहं चिन्तयामि। मया सम्यक् एव लिखितं, परन्तु अहमपि मम मनसि भ्रमः जातः। यथा अपराधदण्डानाम् अकारान्त नपुंसकलिङ्ग षष्ठी बहुवचनम्। अस्तु, अपराधम् अनतिक्रम्य यथापराधम् महोदय यथा पूर्वे अर्थी प्रबोधि अभवत्, तर्हि अत्र अपि तु दण्डी भवितुं शक्यते स्म न? सर्वप्रथम अर्थीन् अस्ति। ये दण्डिनः, ये दण्डी now so दण्डिनः सन्ति ये, that's a confusion. दण्डिनः अपि भवन्ति अथवा दण्डिनः तु दण्डिन् शब्दस्य, दण्डः दण्डिनः द्वयोः भिन्नम् अहं चिन्तयामि। अत्र पुनः एकवारं पश्यामि, अत्र एव अवगच्छन्तु इदानीं यत्र कोऽपि अस्ति चेत् स्थापयामि। महोदय then previous also इकारान्त शब्द खलु न? हाँ इकारान्त, दण्डिन् नकारान्तः भवन्ति खलु, कामार्चित यथा कामार्चितार्थी शब्द इकारान्त शब्द न भवति, इकारान्त शब्द नास्ति, इकारान्तार्थी तर्हि कवि शब्दवत् भवति वा? महोदय इकारान्तः बहुवचनं कवीनां, सो कामार्चितार्थिनां तर्हि इकारान्त नकारान्त अपि भवेत्, तर्हि तार्थिनामपि भवति। तदेव अर्थिन् शब्दः अस्ति तादृशमेव भवेत् चेत् एतेन कारणेन अर्थिन् शब्दः मया स्वीकृतं। नकारान्त एव। अत्र दण्डानां विषये मम किञ्चित् शङ्काः भवति, अत्र मया द्रष्टव्यम्। नकारान्त वा अकारान्त वा दृष्ट्वा वक्ष्यामि। अन्ते प्रबोधिन् भवति। एकं प्रश्नः महोदय, वदतु। यथा तत्र लिखितमस्ति न, यथा किञ्चित् नीचे करोतु स्लाइड्, यथा कामाचितार्थीनां, तो तत्र अर्थानाम् अपि भवितुं शक्यते। किमर्थम् अर्थीनां? मस्तिष्के आगच्छति अर्थानां यदि भवति तर्हि अर्थः कामयते इति अर्थिनः, अर्थः नास्ति, ये कामयते, अर्थं कामयते इति अर्थिनः। So the person who are asking for the artha is called arthina, like guna shabda and gunin shabda. The person who is having guna is called gunin, guni in the prathama vibhakti. Similarly, the person who is asking for the artha in this case is as a money or value or something. So those who are desiring money from them is arthinaha. अत्रापि बोधिनः सत्यं। तत्र विद्यार्थी अस्ति चेत् विद्यार्थिन् प्रातिपदिकं भवति, विद्यार्थी विद्यार्थिनौ विद्यार्थिनः, तावदेव अर्थिनः अर्थिन् शब्द भवति, अर्थी अर्थिनौ अर्थिनः। महोदय यथा एवं लिखितमस्ति तत्र, यथा अपराधदण्डानाम् अकारान्तः पुल्लिङ्ग शब्दं महोदय, नाट् नपुंसकलिङ्गम्। अमरकोशे पुल्लिङ्गं महोदय। अस्तु, धन्यवादः। मया बहु टङ्कणदोषाः कृताः विद्यन्ते, कृपया क्षमां करोतु। यथा कियत् सुन्दरं स्लैड्स् सन्ति सर्वे। यथा अपराधदण्डाः यथा अपराधदण्डं येषां ते, so they were giving the penalty as per the doshah committed by them.
सो यथापराधदण्डाः तेषां यथापराधदण्डानां। नौ यथा कालप्रबोधिनां नकारान्त अत्रापि पुल्लिङ्ग शब्द भवति। महोदय टङ्कन् दोष कुत्र अस्ति? अत्र नकारान्तः अकारान्तः तत्र किमपि भवति वा कुत्र अकारस्य इदानीं नास्ति, मया सम्यक् कृतं, चिन्ता मास्तु। यथा कालप्रबोधिनां नकारान्त पुल्लिङ्ग षष्ठी विभक्ति बहुवचनं। यथा कालं कालम् अनतिक्रम्य। सो अकॉर्डिंग टू द एज दे वर according to the kala samayah they were doing their job, they were doing their work. यथा काल प्रबोधिनः यथा कालं प्रबोधन्ति तच्छील्येन इति तेषां। ताच्छील्यं किमर्थं So महोदय? it is according prabodhanti tatshilyam is a technical term. We can just write iti. It doesn't requirement. It is written in the grammar as a tatshilyena. So similarly there shilam asti, like vidyati vidya arthayatim tatshilyena edis iti asti. So they are desirous of getting the vidya, vidyarthinah. Vidya tatra na tasmin nasti. They are arthinah. So they are asking for, they are learning the vidya. In that film, that artha. So this slok over everyone. Anyone has any doubt? No, Mahoday. No. नपुंसकलिंग अपराध न सर्वत्र पुल्लिंग शब्द अस्ति। अपराध दंड न अपराध इति नास्ति। सी अपराध, दिस इज बहुव्रीहि समास। बहुव्रीहि समास अस्ति खलु। बहुव्रीहि समासे यस्य वर्णनं भवति तस्य एव विशेषणं भवति। बहुव्रीहि समासपदं विशेषणत्वेन आगच्छति। यथा कालप्रबोधिनां रघूणां। सो रघुणम् इति वयं पुल्लिंग शब्द स्वीकुर्मः चेत् यथा कालप्रबोधिनाम् एतदपि पुल्लिंग शब्द भवति। नौ चतुर्थं सप्तमं श्लोकम्। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां। सत्या भगिनी वक्तुं शक्नोति वा? मम ध्वनि वदामि वा? अहं वदामि। सन्ध्या रवि। सन्ध्या भगिनी वदतु। परन्तु ये वक्तुम् इच्छन्ति वीडियो दर्शयतु। सीवियर थ्रोट प्रॉब्लम महोदय। न कापि त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। उत्तमम्। अन्य कोऽपि? दक्षा भगिनी वदतु। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। उत्तमम्। अन्य कोऽपि एकवारं? एतावत्पर्यन्तं न कोऽपि उक्तं अहं तस्मै आह्वयामि, ताम् आह्वयामि। का अस्ति, वक्तुम् इच्छति वा? एतावत्पर्यन्तं येन न उक्तं। मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। उत्तमम्। इदानीं पदच्छेदः।
मया लिखितमस्ति तथापि पदच्छेदं कुर्वन्तु। अहं वदामि। न जानामि भगिनी, वदतु, हस्तम् उन्नयतु, न जानामि कः वदति। अहं भवानी। अस्तु, वदतु। त्यागाय समृद्ध अर्थानां सत्याय मितभाषिणां यशसे विजिगीषुणां प्रजायै गृहमेधीनाम्। उत्तमम्। इदानीं वाक्यविश्लेषणं करोतु। वाक्यविश्लेषणम् इत्युक्ते अत्र क्रियापदं किम्, अन्वयः कथं करणीयं, विभक्तयः का विभक्तयः सन्ति ते। क्रियापदम् अस्ति वक्ष्ये अग्रे आगच्छति खलु। कः वक्ष्ये अहं इदानीम् अन्वयं न करणीयम्, अनन्तरम् आदौ वदतु, विभक्तयः वदतु। विभक्तय वक्ष्ये क्रियापदम् अहं प्रथमा विभक्ति अर्थानां सत्याय त्यागाय सत्याय प्रजायै चतुर्थी विभक्ति अस्ति। यशसे अपि आम् अर्थानां भाषिणां विजिगीषूणां गृहमेधीनां षष्ठी विभक्ति अस्ति। सन्ति। उत्तमम्। धन्यवादः। अत्र श्लोकस्य अर्थः आदौ वयं जानीमः। त्यागाय संभृतार्थानां, ते धनस्य सञ्चयनं कुर्वन्ति, परन्तु किमर्थं कुर्वन्ति? त्यागाय, अन्येभ्यः यदा दानं दत्तवन्तः तेभ्यः एव ते धनस्य सञ्चयनं कुर्वन्ति। सत्याय मितभाषिणां, सर्वदा सत्यं वचनं वदन्ति। इत्युक्ते मितभाषिणः सन्ति। वयं जानीमः, यदा वयं बहु जल्पयामः तर्हि किमपि असत्यं वक्तुं प्रयत्नम् अपि भवितुम् अर्हति, अस्माकं दोषः अपि भवति, परन्तु ते सत्याय सर्वत्र मितभाषिणः सन्ति, यत्र सर्वदा सत्यमेव वदन्ति। अस्तु, सत्याय मितभाषिणां। सत्य के लिए वो कम बोल रहे थे। यशसे विजिगीषूणां, ते सर्वे राजानः सन्ति खलु, क्षत्रियः। तेषां विजेतुं ते सर्वे विजेतुम् इच्छवः। तत्र सन्नन्तः प्रयोगः, विजेतुम् इच्छवः, विजिगीषवः तेषां। So they should have, in fact, that inside, the thought process of conquering the land and to expand their kingdom. But for what? Yashase, just for the fame and the kirti. And accordingly, they have that Rajya up to Asamudra Kshitishanam, because they have all conquered all the lands of the world. Yashase, because only for the fame, not for the money, they have conquered everything. Now, Prajaye Gruhamedhinam. It's a very beautiful usage of the word. Prajaye Gruhamedhinam. Te गृहस्थाश्रम अपि भवन्ति तेषां, ते विवाहम् अपि कुर्वन्ति स्म, परन्तु किमर्थं कुर्वन्ति? केवलं प्रजायै, अन्य कोऽपि अर्थः नास्ति। सर्वत्र विषयवासिनम् अपि विषयवासना अपि भवति, तेषां कृते सर्वे कुर्वन्ति, परन्तु एते राजानः सर्वे प्रजायै एव गृहमेधिनाम् इति। गृह इति शब्दस्य अर्थः तारः अपि भवति, तारः अपि भवति, पत्नी अपि भवति। ते मेधन्ते, सङ्गच्छते। मेधन्ते इत्युक्ते सङ्गच्छते। So they were copulating with the wives only for the purpose of the praja, for the santanutpatti and nothing else. So they had that thing in the mind
we will not do any Vishay Vasana in it. So once they have that praja, and so they stopped using all these things. And Satyaya Prajayai Grahamedhinam. We will come try understand each and every word separately. So Tyagaya Sambhrutarthanam Satyaya Mitabhashinam Yashase Vijigishunam Prajayai Grahamedhinam Raghunam Anvayam Vakshye. सामान्यार्थ वयं पश्यामः. उषा भगिनी वदति वा सामान्यार्थः? आं महोदय. सामान्य अर्थः ये सत्पात्रेभ्यः दातुम् अर्थसञ्चयम् अकुर्वन् तु दुर्व्यापाराय ये सत्यस्य रक्षणाय मितभाषणशीलाः आसन् न तु अन्येषाम् उपेक्षायै यथा गर्वितः जनः अन्यम् उपेक्षते ये कीर्तयै विजेतुम् इच्छुकाः आसन् न तु अर्थसंग्रहाय ये संतानाय गृहस्थाश्रमं प्राविशन् न तु कामोपभोगाय तादृशानां रघूणाम् अन्वयं वक्ष्ये. अवगच्छन्ति वा? जी. दानशीलानां सत्यभाषिणां यशसे विजेतुम् इच्छुकानां संतानाय गृहस्थानां रघूणाम् अन्वयं वक्ष्ये. सामान्यार्थः. English meaning, I shall describe the race. So I shall describe the race of Raghus who amassed wealth for donation, spoke truth, won for fame, and married for progeny. इदानीं चित्रमाध्यमेन वयं पश्यामः श्लोकस्य अन्वयः कथं क्रियमाणमस्ति. Mother, previous slok is stating that if somebody is required of the mentioned things, for that purpose he should study the Raghuans. I didn't get you, sir. Can you please elaborate? Mother, just now we go through that the previous slok. This one, it meaning says mahatvam of that Raghuvansam. ते राजानः कीदृशाः आसन्. So these are all visheshanas of the Raghuna. अच्छा, रघु विषय. हाँ, ये रघवः सन्ति तेषां विशेषणानि सन्ति. अस्तु. अहं वदामि. क वदति? सुजाता. न, सुजाता भगिनी बहुवारम् उक्तवती. इदानीम् अन्येभ्यः अवसरं ददातु. अहं वदामि. रीटा भगिनी वदतु. रीटा भगिनी अपि एकवारम् उक्तवती खलु? श्लोकमेव गायामि गीतवती. अच्छा, अस्तु, भवती वदतु, चिन्ता मास्तु. अहं त्यागाय. आदौ विशेषण अत्र किं किम् अस्ति इति अस्मान् बोधयतु. विशेषणं संभृत अर्थानां मितभाषिणां विजिगीषूणां गृहमेधिनां. ये चार. इदानीम् अन्वयं करोतु. अहं त्यागाय संभृत अर्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां रघूणाम् अन्वयं वक्ष्ये.
उत्तमम्। अवगच्छन्ति सर्वे? अहम् अहं किं वक्ष्ये? अन्वयम्। केषाम् अन्वयम्? रघूणाम् अन्वयम्। कीदृशानां रघूणां? संभृतार्थानां, मितभाषिणां, विजिगीषूणां, गृहमेधिनाम्। इदानीम् अत्र प्रयोजनं हेतुः अपि भवति। अत्र किमर्थं संभृतार्थानां त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां तादृशाणां रघूणाम् अन्वयं वक्ष्ये इति। अस्तु। तो ये सत्पात्रे विनियोगाय धनसञ्चयनम् अकुर्वन् सत्यस्य रक्षणाय अल्पं भाषन्ते स्म कीर्त्यै विजेतुम् इच्छुकाः संतानप्राप्त्यै विवाहम् अकुर्वन्। So these are the four meanings. Now व्याकरणंशाः। संभृतानां संभृतानां समासः संभृतः अर्थः यैः ते संभृतार्थाः तेषां। संभृतः to accommodate, to amass. Artha is wealth. संभृतः अर्थः यैः ते संभृतार्थाः तेषां संभृतार्थानां। मितभाषिणां मितं भाषन्ते इति मितभाषिणः तेषां मितभाषिणां। विजिगीषूणां विजेतुम् इच्छवः सन्नन्तः विजेतुम् इच्छवः विजिगीषवः तेषां। विजिगीषूणां गृहमेधिनां गृहम् इत्युक्ते दारान् मेधन्ते सङ्गच्छते इति। गृहमेधिनां तेषाम्। अत्र गृह इति दारा इति पत्नी पत्नी इत्यस्य अन्य अर्थः अस्ति। सो देयर आर सिनोनिम्स। गृह इति गृहम् इति अस्माकं गृहमपि भवति। गृह इति पुल्लिङ्ग् अस्ति चेत् पत्नी अपि भवति गृह। दाराः पुल्लिङ्ग् शब्द परन्तु नित्य बहुवचने दाराः। कलत्रं नपुंसकलिङ्ग। दारा नकारान्त पुत्र। दाराः पुल्लिङ्ग् शब्द। दाराः पत्न्यः। मेधिनां मेधिनाम् इति नकारान्त शब्द पुल्लिङ्ग् षष्ठी विभक्ति बहुवचन। मेध टू यूनाइट प्लस इनि प्रत्यय मेधिनां। त्यागाय लिखितमस्ति महोदय नकारात्मक। कहाँ पर लिखा है? गृहमेधिनां गृहम् दारान्। ग्रह उसका अर्थ मैंने लिखा है। ग्रह का मतलब होता है पत्नी। दारा का भी अर्थ होता है पत्नी। दारा पुल्लिंग शब्द है, ग्रह भी पुल्लिंग शब्द है। दारान। हाँ, ग्रहम एक है, दारान है वो हमेशा पुल्लिंग वचन में बहुवचन में ही यूज होता है। यदि आपकी एक पत्नी भी होगी तो दारा यदि मुझे शब्द यूज करना है तो मैं आपको दारा शब्द बहुवचन में ही यूज करना पड़ेगा। और सन्नता अस्ति तत्र उ प्रत्यय किं कारणे तत्र? सन्नन्तः अस्ति। जेतुम् इच्छवः जिगेषवः। हाँ, उ प्रत्यय सनंत। सनंत में मैंने पहले पढ़ाया था। सनंत में लट लकार में होने से विजिगीषति होगा और उ प्रत्यय होने से विजिगीषु होगा और उसकी जो इच्छा होती है वो विजिगीषा होगी। विजेतुम इच्छा विजिगीषा, विजेतुम इच्छुः विजिगीषुः और विजेतुम इच्छति विजिगीषति। ठीक है। अर्थाय अकारांत नपुंसकलिंग चतुर्थी एकवचन। सत्याय अकारांत नपुंसकलिंग चतुर्थी एकवचन। यशसे सकारांत शब्द यशस शब्द नपुंसकलिंग चतुर्थी एकवचन। So we have completed up to 5, 6 and 7. 3 shlokas we have completed.
We have any questions? You can please ask. Mother, which book we can buy, or mate e-book or Raghuvansham? Raghuvansham by M.R. Kale. You can download M.R. Kale, Raghuvansham by M.R. Kale. It is M.R. Kale. It's in English. M.R. Kale, K-E-L-E. Kale. I'm sorry. पुनः बतु महोदय लिखता